इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेल जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तल्जन्मचित्ती स्वा तीर्थोत्तम भवै नीरै क्षीरवादरूपकै स्नप्यामि सजन्माप्ताञ्जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरांतान जलिन स्नापमिति स्वा। ओम ह्रीं श्री विश्वादि वीरांतान जलिन स्नापमिति स्वा। सकल भुवननाथम तब जिनेन्द्रम सुरेन्द्र रविष्माप्तम स्नातकम स्नाप्य यद्विश्वाराविन्द्रा प्रभात भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांत जलिन स्नापमिति स्वा। ओम ह्रीं श्री विश्वादि वीरांतान जलिन स्नापमिति स्वा। ओम ह्रीं श्री विश्वादि वीरांतान जलिन स्नापमिति स्वा। ओम ह्रीं श्री विश्वादि वीरांतान जलिन स्नापमिति स्वाहा। ओम ह्रीं सुगंधित बपु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शलिनी स्वामते स्वाहा। ओम ह्रीं श्वेत रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं मलमूत्र रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं हितमित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं अतुलवल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं श्वेत रक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलिनी नमः। स्वामते स्वाहा। ओम ह्रीं सम चतुर्थ संस्थान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं वज्र विषम नारद सहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलिनी नमः। स्वामते स्वाहा। ओम ह्रीं सुविक्षिता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं आकाश गमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं कमलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं अपलक दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं छाया रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं सर्वभाषा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं मैत्री भाव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं दिशा निर्मलता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलिनी नमः। स्वामते स्वाहा। ओम ह्रीं निर्मल आकाश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं सर्व ऋतु फलित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलिनी नमः। स्वामते स्वाहा। ओम ह्रीं निर्मल भूमि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं स्वर्ण कमल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं जयध्वनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं सुगंधित पवन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलिनी नमः। स्वामते स्वाहा। ओम ह्रीं गंधोदक वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलिनी नमः। स्वामते स्वाहा। ओम ह्रीं कंटक भूरहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं पंच आश्चर्य विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं धर्म चक्र विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं अष्टमंगल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं सिंहासन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं चतुष्षष्टि चामर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं छत्रत्रय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं दुंदुभि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलिनी स्वामते स्वाहा। ओम ह्रीं पुष्प वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय। जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अनंत बल विशेषण युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अवधि ज्ञान बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम मने प्रज्ञान बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम केवल ज्ञान बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम बीज बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। सह। ओम ह्रीं अरम पदानुषाणि बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम सभिन्न स्रोतत्व बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दूरस्वादित्य बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दूरघ्राणत्व बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दूरश्रवणत्व बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दूरदर्शित्व बुद्धिरिद्युक्त श्री मनुष्वतनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दसपूर्वित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम प्रज्ञाश्रमण बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम प्रत्येक बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम बादित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अणिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं महिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं लघिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं गरिमा विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम प्राप्ति विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम पराक्रम विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम ईशत्व विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अप्रतिघात विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अंतर्ध्यान विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम कामरूप विक्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम नवस्थलगामी चाणिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम जल चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम जंघाचारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम फल पुष्पत्र चारणिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम अग्निधूम चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम मेघधारा चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम तंतु चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम ज्योतिष चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम मरुच्चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम उग्र तप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दीप्त तप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम तप्त तप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम महातप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम घोर तप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम घोर पराक्रम तप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अघोर ब्रह्मचर्य तप श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम मन वचन काय त्रियुग श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम आमुर्ष औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम छल औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम जल औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम मल्ल औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम विप्रस औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम सर्व औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम मुख निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ओम ह्रीं अरम दृष्टि निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शुभंति सह। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरुते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच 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 पच। ओम नमो रम झम झीम छीम हम शाह झम वम ह्रा या शाह छाम छीम छूम छे छै छोम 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 छम छा छीम ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमोरिते भगवते श्रीमते ठाठ। अस्माकं भारतवर्ष में जितने आचार्य मुनि का छुल्लक छुल्लक से समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु सहाय अस्माकं कार्यसिद्ध्यार्थं सर्वार्थं श्रीमद्भगवत अर सर्व परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान भूषण जी, श्रीमती रेखा जी, आशीष जी, दीपा जी, आदिराज जी, आयशा जी, अंबर जी, संजय जी, स्मिता जी, अस्सा जी, वृंदा जी, हर्षी दिल्ली परिवार के लिए मंगलमय शुभकामना। श्री श्रीमती कुमुद देवी जी जैन, श्रीमती प्रीति जी, आयुष जी, ईशान जी, सौर्य जी, मेरठ परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ वीरसेन जी, गुणमाला जी, जगदीश जी, शरद जी, मेघा जी, विकास जी, शालिनी जी, राहुल जी, नितिका जी, आरजाव जी, अस्य जी, टेस्य जी, काव्य जी, सियाल जी, नायसा जी, असंबर जी, दिल्ली परिवार के लिए शुभकामना। श्रेष्ठी बिमला देवी जी, निखिल जी, श्रद्धा जी, अक्षय जी, अक्षय जी, अमोल जी, मीना जी, श्वेत जी, मनोहर जी, शिल्पा जी, नयन जी, निमेश जी, अनीता जी, समस्त परिवार पुलगांव के लिए मंगलमय शुभकामना। श्रेष्ठीमती कांता जी, राहुल जी, श्रीमती आयुषी जी, रजत जी, रचिता जी, आरव जी, रिदान जी, आरुष जी, तनुज जी, दिल्ली परिवार के लिए बहुत बहुत मंगलमय। प्राची जैन परीक्षा में सफलता की बहुत बहुत मंगलमय शुभकामना। सूरज देवी जी, राजकुमार जी, सपना जी, टोनी जी, मोनिका जी, प्रभाकर परिवार किशनगढ़ मदनगंज निवास, आशा जी जैन पत्नी कमलकांत जी जैन, जैन नमके अजमेर निवासना, श्रेष्ठी वैभव जी, प्रमोद जी, कविता जी, दिल्ली निवासना, रेणु जी पुत्री शिवा जैन, सरोज जैन समस्त परिवार सोनीपत हरियाणा निवास, रेणु जैन, अक्षिता जैन समस्त परिवार शाहदरा दिल्ली निवासना, शरद कुमार जैन धर्मपत्नी सुधा जैन सतना निवासना, सुभाष जी, सरोज जी, रेणु जी जैन समस्त परिवार सोनीपत हरियाणा के शुभकामना। राजेश जी, ऋतिक जी, सुषमा, सुनीता जी, तान्या जी, विघ्न बाधा दुगुणान मंगल शुभकामना। सागर निवासना उपस्थित समस्त श्री शांति भट्टारक पाद में प्रसादात सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सस्य पर स्वर्ग प्रसन्तुना। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशति अरंत भगवंता सर्वज्ञ परमंगल नाम दिया समस्त शांतिहारा परिवार मित्र सिद्धिं तनवंतु सद्धर्म का सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकरा श्रीमद रत्नातिरुपाय दिव्य तेजमूर्ते प्रभा मंडन मंडिताय द्वादश गण शतानंद चतुर्थ सहिताय समोसरण केवल ज्ञान लक्ष्य सुभिता अष्टदोष षट्चत्वारि गुण सहिताय परमेष्टि परम पविताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय तलुक मही व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन भी सुखदाय तुलुक वसंकराय सत्य ज्ञानाय ब्रह्मणत भरत फणामंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठमान भूषण जी, श्रीमती रेखा जी, आशी जी, दीपा जी, आदिराज जी, आयुषा जी, अंबर जी, संजय जी, स्मिता जी, अस्सा जी, वृंदा जी, हरजी दिल्ली परिवार के लिए मंगलमय शुभकामना। श्री श्रीमती कुसुम देवी जी, श्रीमती प्रीति जी, आयु जी, ईशान जी, सौर्य जी, मेरठ परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठीमान वीरसेन जी, गुणमाला जी, जगदीश जी, शरद जी, मेघा जी, विकास जी, शालिनी जी, राहुल जी, नितिका जी, आरजव जी, अस्य जी, टिस्सा जी, काब जी, सिहल जी, नायसा जी, दिल्ली संबर जी, दिल्ली परिवार शुभकामना। श्री श्रीमती विमल देवी जी, निखिल जी, श्रद्धा जी, अक्षय जी, अमोल जी, मीना जी, सुयज जी, सी में सफलता की शुभकामना। प्राची सी में सफलता की मनोहर जी, शिल्पा जी, नयन जी, निमेश जी, अनीता जी, पुलगांव महाराज के लिए बहुत बहुत शुभकामना। श्री श्रीमती कांता जी, राहुल जी, श्रीमती आयुषी जी, रजत जी, रचिता जी, आरव जी, रिदान जी, आरुष जी, तनुष जी, दिल्ली परिवार के लिए मंगल। प्राची जैन सी में सफलता की बहुत बहुत मंगल शुभकामना। सूरज देवी जी, राजकुमार जी, सपना जी, टोनी जी, मोनिका जी, पराका परिवार मदन निवास, आशा जी पत्नी कमलकांत जी, अजमेर निवासना, वैभव जी, प्रमोद जी, कविता जी, दिल्ली निवासना, रेणु जी पत्नी पुत्री सुभाष जैन, सरोज जैन समस्त परिवार हर सोनीपत हरियाणा निवासना, रेणु जी, अक्षिता जी जैन शाहदरा दिल्ली निवासना, स्वर्गीय शरद जी जैन धर्मपत्नी श्रीमती सुधा जैन सतना निवासना, सुभाष जी, सरोज रेणु जी समस्त परिवार हरियाणा सोनीपत निवास, सरोज जी, ऋतिक जी, सुनीता जी, तान्या जी, विघ्न बाधा निवारण सागर निवासना, समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता, समस्त मंदिर निर्माता, समस्त गोस्वामी, समस्त परिवार के लिए बहुत बहुत मंगलमय। प्राची जैन सी में सफलता की शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो श्रीजन अभिषेक सेवका नाम सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दोषमशाय दिव्य तेजमूर्ताय नमः। श्री शांतिनाथाय शांति कराय सर्व विघ्न प्रनाशनाय सर्वगोपत विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांति कराय। ओम ह्रां ह्रीं ह्रूं ह्रं औसनम मम सर्वविघ्न शांतिं कुरु कुरु मम तुष्टिं कुरु कुरु मम पुष्टिं कुरु कुरु स्वाहा। मम कामं पति कामं वली कामं क्रोधं पापं वैरं च अग्निवायु भयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्व विघ्नं राज भयं सर्व दुष्ट भयं सर्व सिंगादि भयं ग्रह भयं दोष व्याधिं राम रं च सर्व परमंत्रं सर्व आत्मघातं परघातं च शूल रोगं कुक्षि। अक्षिरोगम अक्षिरोगम शिरोरोगम जररोगम हृदय रोगम मधुरोगम कनरोगम फंगस रोगम कैंसर रोगम लंपी रोगम समस्त रोगम सन्नरमारे सर्गजस्सुगु महिष्मारे सर्वासधान विचतो गल पत्र पुष्प फल मारे राष्ट्रमारे क्रूर वैताल साकनी डाकनी भयानी सर्वेदनियम सर्वोनियम सर्वासमारे अस्माकं श्रावक श्रेष्ठमान भूषण जी श्रीमती रेखा जी आशीष जी दीपा जी आदिराज जी आयुषा जी अंबर जी संजय जी श्रीमता जी अस्सा जी वृंदा जी हर्षी दिल्ली परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमती कुसुम देवी जी श्रीमती प्रीति जी आयुष जी ईशान जी सौर्य जी मेरठ परिवार के लिए शुभकामना। श्रेष्ठ वीरसेन जी गुणमाला जी जगदीश जी शरद जी मेघा जी विकास जी शालिनी जी राहुल जी नित्या जी आरजव जी अस्सा जी टिशा जी काव्य जी सिहल जी नायसा जी संबर जी समस्त परिवार दिल्ली के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमती विमल देवी जी निखिल जी श्रद्धा जी अक्षय जी अक्षय जी अमोल जी मीना जी सुयज जी मनोहर जी शिल्पा जी नयन जी निमेश जी अनीता जी समस्त परिवार पुलगांव महाराष्ट्र के लिए बहुत बहुत मंगल शुभकामना। श्रेष्ठ श्रीमती कांता जी राहुल जी श्रीमती आयुषी जी रजत जी रचिता जी आरव जी रिदान जी आरुष जी तन्यूज जी जैन दिल्ली परिवार के लिए मंगल शुभकामना। प्राची जैन सीमा सफलता की शुभकामना। सूरज देवी जी राजकुमारी सपना जी टोनी जी मोनिका जी जैन प्रागा परिवार मदनगंज किसान शुभकामना। आशा जी पत्नी कमलकांत जी परिवार अजमेर अजमेर के लिए शुभकामना। वैभव जी प्रमोद जी कविता जी दिल्ली निवासना रेणु जी पुत्री सुभाष सरोज जी जैन समस्त परिवार सोनीपत हरियाणा निवासना रेणु जी अक्षिता जी जैन सहादरा दिल्ली निवासना स्वर्गीय सरज जी धर्मपत्नी सुधा जी जैन समस्त परिवार सतना निवासना राजेश जी ऋतिक जी सुनीता जी तान्या जी विघ्न बाधा निवारण सगर निवासना समस्त तीर्थरक्षक समस्त गोरक्षक समस्त विधानकर्ता समस्त निर्माण जिनका जन्मदिन शुभकामना, जिनकी विवाह वर्षगांठ उनकी शुभकामना। किसी परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र समाप्त की मंगल। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शानदार तो समस्त परिवार के लिए मंगल शुभकामना। अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्ट अंकतान मंत्र तंत्र दृष्टि मिष्टि छल सिद्ध दोषान सर्व दुष्ट देव दाना भिन्न नह सिंह निकृत दोषान सर्वाष्टकुली नागजनित विषयानि तर स्थावर जंगम रसिक सर्पादि कृत दोषान सर्वाष्ट परसत्पाठन विद्वेषन मोहन वसीगण दोषान ओम ह्रीं सभ्य सिद्ध दिगंबर जन ज्ञानोदिति छित नारी लस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण काना सन्नत संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौरवी शांति पूरा पूरा सर्जीवानंद सर्जनानंद सर्वभ्यानंद सर्वगोकुलानंद सर्वराजानंद सर्वग्राम नगर खेट करबट मट्ट पत्तण संवानंद सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्य चौर्गं सस्रेस्तु विधेयते श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु समस्त अंतर परिवार मंगल तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्दानि सदा सन्तु सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसनाहन विद्यान वृत्ताणम रोम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसनाहन विद्यान वृत्ताणम रोम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसनाहन विद्यान वृत्ताणम रोम सब शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासम सकल सुख फलदल्पम धीरम वीरम समुचित कीर्तिम सिद्धिं वृद्धिं समृद्धि प्रतिद्वच्चै प्रतापम कांतिम शांति समाधि वृतता जगमा मुत्माम शांतिधारा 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 संपूज गानाम प्रतिपालकनमितीन्द्र समान तपोधनानम देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।